नमस्तेस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र गदाहस्ते महालक्ष्मी नमोस्तुते। नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपाप हरे देवी महालक्ष्मी नमोस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमोस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते। आद्यन्तरहिते देवी आद्यशक्ति महेश्वरी योगजे योगसम्भूते महालक्ष्मी नमोस्तुते। स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातर् महालक्ष्मी नमोस्तुते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्थिते जगन्मातर् महालक्ष्मी नमोस्तुते। महालक्ष्म्याष्टकं स्तोत्रं यः पठेत् भक्तिमान् नरः सर्वसिद्धिम् अवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेत् नित्यं महापाप विनाशनं द्विकालं यः पठेत् नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेत् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेत् नित्यं प्रसन्ना वरदा शुभा। इति श्री महालक्ष्म्याष्टकस्तोत्रं सम्पूर्णम्।
हरिरुद्रपितामह विष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिवृन्दगजेन्द्रसमानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्धसुधा हिमधामयुतं शारदम्बरबिम्बसमानकरं शशिशुद्धसुधा हिमधामयुतं शारदम्बरबिम्बसमानकरं बहुरत्नमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम्। विभूषितभूतिपवं भवभावविभावितभिन्नपदं कनकाब्जविभूषितभूतिपवं भवभावविभावितभिन्नपदं प्रभुचित्तसमाहितसाधुपदं तव नौमि सरस्वती पादयुगम्। भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं भवसागरमज्जनभीतिनुतं प्रतिपादितसन्ततिकारमिदं विमलादिकशुद्धविशुद्धपदं तव नौमि सरस्वती पादयुगम्। मतिहीनजनाश्रयपारमिदं सकलागमभाषितभिन्नपदं मतिहीनजनाश्रयपारमिदं सकलागमभाषितभिन्नपदं परिपूरितविश्वमनेकभवं तव नौमि सरस्वती पादयुगम्। भीतिपदं गुणगौरवगर्वितसत्यपदं गुणनैककुलस्थितिभीतिपदं गुणगौरवगर्वितसत्यपदं कमलोदरकोमलपादतलं तव नौमि सरस्वती पादयुगम्। ॐ अस्य श्रीदेवी कवचस्तोत्रमहामन्त्रस्य ब्रह्मा ऋषिः अनुष्ठुप् छन्दः महालक्ष्मीर्देवता ह्रां बीजं ह्रीं शक्तिः ह्रूं कीलकं श्रीमहालक्ष्मीप्रसादसिद्ध्यर्थे जपे विनियोगः।
ह्राम् इत्यादि षडङ्गन्यासः ध्यानम्। सौवर्णाम्बुजमध्यगां त्रिनयनां सौदामिनी सन्निभां शङ्खं चक्रवराभयं च दधतीम् इन्दोकलां बिभ्रतीं ग्रैवेयाङ्गदहारकुण्डलधराम् आखण्डलाद्यैस्तुतां ध्यायेद्विन्ध्यनिवासिनीं शशिमुखीं पार्श्वस्थपञ्जाननाम् शङ्खं चक्रमथो धनुं च दधतीं बिभ्रामितां तर्जनीं वामे शक्तिमसिं शरान् कलयतीं तिर्यक्त्रिशूलं भुजै सन्नद्धां विविधायुधै परिवृतां मन्त्रीं कुमारी जनै ध्यायेदिष्टवरप्रदां त्रिनयनां सिंहाधिरूढां शिवाम् वाणीपतेर्वरविमोहितदुष्टदैत्य दर्पाहि दष्टमनुजारिकुलाहितानि तच्छृङ्गमध्यनडनेन विहन्यमाना रक्षां करोतु मम सा त्रिपुराधिवासा शङ्खासि चापशरभिन्नकरां त्रिनेत्रां तिक्मेतरां शुकलया विलसत्किरीटां सिंहस्थितां ससुरसिद्धनुतां च दुर्गां दूर्वानिभां दुरितवर्गहरां नमामि। मार्कण्डेय उवाच यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति च अष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिता उक्तान्येतानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्यगतोरणे विषमे दुर्गमे चैव भयार्ता शरणं गता न तेषां जायते किञ्चित् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या स्मृता नूनं तेषा वृद्धि प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसे तान् संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना महेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुला शङ्खं चक्रं गतां शक्तिं
हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्दायुधं त्रिशूलं च शार्गायुधमनुत्तमम् दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीथं देवानां च हिताय वै महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्ष्ये शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामैन्द्री आग्नेयाम् अग्निदेवता दक्षिणे चैव वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी रक्षेदुदीच्यां कौबेरी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् अधस्ताद्वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा शववाहना जया मे चाग्रतः पादु विजया पादु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्योतिनी रक्षेत् उमा मूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेत् यशस्विनी नेत्रयोश्चित्रघण्टा च यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुगं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकां नलकूबरी खड्गधारुण्युभौ स्कन्धौ बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीषु च नखान् शूलेश्वरी रक्षेत् कुक्षिं रक्षेन्नळेश्वरी स्तनौ रक्षेन्महालक्ष्मी मनःशोकविनाशिनी हृदयं ललिता देवी उदरं शूलधारिणी नाभिं च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा भूतनाथा च बेड्रं मे गुदं महिषवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जङ्घे महाबला प्रोक्ता जानुमध्ये विनायकी गुल्फयोर्नारसिंही च पादपृष्ठे मिदौजसी पादाङ्गुली श्रीधरी च पादाधस्थलवासिनी नखान् दंष्ट्राकराळी च केशांश्चैर्वोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामांसान्यस्थिमेदांसि पार्वती आन्त्राणि कालरात्रीश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी नखज्वालाम् अभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्षेन्मे धर्मचारिणी प्राणापानौ तथा व्यानं समानो दानमेव च यशकीर्तिं च लक्ष्मीं च सदा रक्षतु चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीं भार्यां रक्षतु भैरवी मार्गं क्षेमकरी रक्षेत् विजया सर्वतः स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी
जयन्ती पापनाशिनी। पदमेकं न गच्छेत्तु यदिच्छेत् शुभमात्मनः कवचेनावृतो नित्यं यत्र यत्र हि गच्छति। तत्र तत्रार्थलाभश्च विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तमाप्नोति निश्चितम्। परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्य संग्रामेष्वपराजितः। त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभम्। यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः देवी कला भवेत् तस्य त्रैलोक्येष्वपराजितः। जीवेद्वर्षशतं साग्रम् अपमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः। स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम् आभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले। भूचरा खेचराश्चैव जलजाश्च उपदेशिका सहजा कुलजा माला डाकिनी शाकिनी तथा। अन्तरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताळा कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते। मनोन्नतिर्भवेत् राज्ञ तेजो वृत्तिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले। जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावत् भूमण्डलं तिष्ठेत् सशैलवनकाननम्। तावत् तिष्ठति मेदिन्यां सन्तति पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम्। प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते। ॐ इति देव्या कवचं सम्पूर्णम्।